ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम वैश्वानराय मेलुषे सजोषाः कथादाशे माग्नये बृहद्भाः अनूनेन बृहता वक्षथेनोपस्तभायदुपमिन्नरोधाः मानिन्दतय इमान् मह्यं रातिं देवो ददो मर्त्याय सुधावान् पाकाय गत्सो अमृतो विचेता वैश्वानरोऽनृतामो यह्वो अग्निः सामद्विपरहामहि तिक्मभृष्टिः सहस्रारेता वृषभस्त्विष्मान् पदह्नघोरपागोह्यं विद्वान् अग्निर्मह्यं प्रेदुवोचन्मनीषां प्रताङ् अग्निर्बाभसत्तिग्भजं भस्तिपिष्ठेन शोजुषाय सुराधाः प्रये मिनन्त्यवरोणस्य धाम प्रिया मित्रस्य चेतातो ध्रुवानि अभ्रातरो न योषानोऽव्यं तः पतिरिपो न जनायो दुरेवाः पापासस्सन्तो नृता सत्या इदं पदमाजनता गभीरम् ॐ इदं मे अग्ने कियाते पावकामीन ते गुरुं भारन्न मन्मा बृहद्दाधाथ दृशदागाभीरय्यक्वं पृष्ठं प्रियासा सप्तधातु तमिन्वे एव सा मनासा मानमभिकृत्वा पुनति धीतिरश्याः ससस्य चर्मन्नधिचारुपृष्णेरग्रे रूपारोपितं च बारो प्रवाच्यं वचा सख्यं मे अस्य गुहाहितमुपानिनिग्वदन्ति यदुस्त्रिया नामपमारे वव्रन् पाति प्रियं रिपोग्रं पदं वेः इदमुत्यन्महि महामनीकय्यदुस्त्रिया स चातपूर्व्यङ्गोः ऋतस्या पदे अधिधीद्यानुगुहारघुष्यद्रघुयद्विवेद अथ द्युतानः पित्रोः स चासामानुतगुह्यञ्चारुप्रश्नेः मातुष्पदे पारमे अन्तिषद्गोर्विष्णुशोचिषः प्रिया तस्य जिह्वा ऋतं वोचेनमासा पृच्छमानस्तवाशसा जातवेदो यदीदं त्वमस्य क्षायसि यद्धविश्वं दिव्ये दिद्रवीणि यत्पृथिव्यां किन्नो अस्य द्रवीणं कद्धरत्नं विनो वोचो जातवेदश्चिकित्वान् गुहाध्वानः परमय्यन्नो अस्य रेकोपदन्दने दानागन्म कामर्यादा वयुना कद्धावा ममच्छागमे मरघवो न वाजं कदा नो देवीरमृतस्य पत्नी सूरो वर्णेन ततनन्नुशासाः अनिरेण वचासा फल्क्वेन प्रतीत्येन गृधना त्रिपासाः अधाते अग्ने किमिहावादन्त्यनायुधा सासाताष्टन्ताम् अस्य श्रियसामिधानस्य वृष्णोवसोरणी कन्दमारुरोच ऋषद्वसान् श्रुतशीकरोपः क्षितिर्न राजा पूर्ववारोद्योत् ऊर्ध्वोषणोध्वरस्य होतरग्ने तिष्ठा देवता तायजीयान् त्वं हि विश्वमभ्यसिमन्मप्रवेदशश्चित्तिरसि मनीषाम् अमोरोः तान्यासादिविक्ष्वाग्निर्मन्द्रो विदथेषु प्रचेताः ऊर्ध्वं भानुं साविते वाश्रेन्मेते धूमं स्थाभायतु पद्याम् तासो जोरणे रातिने घृदाचे प्रदक्षिणे देवतातिमुरानः उदुस्वरुर्नवजानाक्रः पश्व आनक्तिसुधीतस्मेकाः स्तेर्णे बर्हिषि समिधाने अग्न ऊर्ध्वोध्वर्युदुषाणोऽस्थात् पर्यज्ञः पाष्पानहोतात् पृष्ठेदि प्रतिवा उरानः परित्मनामितद्रोरेति होताग्निर्मन्द्रो मधोवचारता वा द्रवं तस्य वाजिनो न शोकाभयं ते विश्वभुवनाय दभ्राड् भद्राते अग्ने स्वनेकसन्त्रघोरस्य सतो विषोणस्य चारोः नयत्ते शोजस्तमा सावरं तनध्वस्मानस्तन्वीरे पाधूः ने ससातुर्जनितोरवारिण मातरा पितरानूचि दुष्टौ अधा मित्रो न सुधीतः पावको ओग्निर्दीधाय मानुषीषु विक्षो वीर्यं पञ्चजीजानं संवसानास्वसारो अग्निं मानुषीषु विक्षो उषर्भधामथर्यो ओणदन्तं शुक्रं श्वासं वर्षन्न तिग्मं दवत्तेऽग्ने हरितो घृतस्नारोहितासरद्वन्तस्वञ्चाः अर्षा सौवृषान् ऋजुमुष्का देवतातिमह्वन्तदस्माः ये हत्येते सह माना अयासस्त्वेषासो अग्ने अर्चयश्चरन्ति शेनासो नदो वसनासो अर्थं तविश्वनसो मारुतन्न श्रद्धाः अकारि ब्रह्मा समिदानतुभ्यं शंसात्युक्थे जाते व्यूधाः होतारमग्निं मनुषो निषेदुर्नमस्यन्ता उषशंसा माजोः अयमिह प्राथमोधाय धातुभिर्होताय ज्येष्ठोध्वरेष्वीद्याः यमप्नावानो भृगावो विरुचुर्वनेश्चित्रं विभ्वं विषेवीशे अग्ने कदातान् षग्भवद्देवश्चेतानम् अधाहित्वा जगद्भिरेमर्ता स्वविक्ष्वीड्यं ऋतावान् विचेत सम्पश्यं दोद्यामियोस्तभेः विश्वेषामध्वराणां स्कर्तारन्दमे दमे आशन्दोतं
विवस्वातो विश्वाश्चर्षणीरभि आजभ्रकेतुमायवो भृगावानं विषे तमीं होतारमानुशक्ति कित्वान् सन्निषेदिरे रन्वम्पा वक्षोज्येष्ठं सप्तधामाभिः तं शश्वातेषु मातृशवनावेतमश्रेतं चित्रं सन्तङ्गुहाहितं सुवेदं कोचिदर्थिनं सस्येद्विजोतासस्मिन्नोधन् रतस्सुधामन् रणयन्ति देवाः महाङ्गग्निर्नमासा रातः व्योवेरध्वराय सदमिदता वा वेरध्वरस्य दोत्यान् विद्वानुभे अन्तारोधासे सञ्चयत्वान् दूतैयसे प्रतिवाउरानो विदुष्टारो दिव आरोधानाने कृष्णं दये मर्षातुः पुरोभाश्चान् दृष्ट्वा अर्चिर्वपुषामिदेकं यदप्रावीता तथा ते अगर्भं सद्यश्चिज्जः तो भवसी दूतः सद्यो जातस्य ददृशा नमो जयदस्य वातो नवाति शोचिः वनक्ति दिग्मामा दुषेषु जिह्वान् स्थिराजिदन्हा देते विजम्भयैः तुषेदन्ना तुषुना ववक्षा तुषन्दोतं कृणुते ह्वो अग्निः वातस्मेलिं साचुते नजोर्वन्नाशुन्नवा जयते हिन्वे अर्वा दूतं वो विश्ववेदं हव्यवाहममर्त्यं यजुष्ठमञ्जसे गिरा स हि वेदावसोधितिं महाङ् आरोधानन्दिवः स देवांग एह वक्षति स वेद देव आनमं देवांग्रता यते मे दाति प्रियानि जिद्वसो सहोतासेदो दोत्यञ्च कित्वांग अन्तरीयते विद्वांग आरोधानन्दिवः ते स्यां ये अग्नये ददाशुर्हव्यदातिभिः य ईं पुष्यं त इन्धते ते राजाते सुवीर्यैः सुवां सोविषन्विरे ये अग्नदध्रेदवाः अस्मे रायो दिवे दिवे सञ्चारन्तु पुरुस्प्राः अस्मे वाजासीरतां स विप्रश्चर्षणीनां शवा सामानुषाणाम् अधिक्षिप्रेव विद्यते अग्ने अमलमहाङ्गास्य इमादे वैञ्जनं यथा बर्हिरासदं समानोषेषु दुर्लभो विक्षुप्रावीरमर्त्यः दूतो विश्वेषां भवत् स सद्मपरिनीयते होता मन्द्रोद्विष्टिषु उत पोतान्निषीदति उत अग्निरध्वर उतो ग्रहपातिर्दमे उत ब्रह्मानिषीदति वेशिह्यध्वरि यतामुपभक्ताजनानां हव्याचमानुषाणां वेशीद्वस्य दूत्या अय्यसुजुजोषोध्वरं हव्यमर्त्यस्य वोढावे अस्माकं जोषध्वरमस्माकै यज्ञमञ्जुरः अस्माकं शृणुधिहवं परिते दुर्लभोरथोऽस्माङ्गश्नोति विश्वताः ये न रक्षासि दाशुषाः अग्नेतमद्याश्वन्नस्तोमयः कृतन्न भद्रं हृदस्पृशं हृद्यामात् ओहैः अथाह्यग्नेकतोर्भद्रस्य दक्षस्य साधोः रथेररतस्य बृहतो बभूथ येभिर्नोऽर्कैर्भवानो अर्वां स्वा अरणज्योतिः अग्ने विश्वेभिस्मना अनेकैः आभिष्टेऽद्गैर्भिर्गणन्तो अग्नेदाशेम प्रदे दिवोणस्तानेन्दुषुष्माः तव स्वादिष्टाग्ने सन्दृष्टिरिदाचिदन्हा इदाचिदक्तोः श्रियरुक्मोणरोचतो पाके घृतन्न पोतं तनूरा रेपाश्रुचे हिरण्यं तत्ते रुक्मोणरोचतस्वधावः कृतञ्चिद्धिष्मासने मिद्वेषोग्न इनोषमर्तात् इत्थाय जामाना धृतावः शिवानसख्या सन्तो भ्रात्राग्ने देवेषु युष्मे सारो नाभिस्सदाने सस्मिन्नोधन् भद्रं ते अग्ने सह सिन्दनीकमुपाकारोचते सूर्यस्य उषदृशेदादृशेन तया चिदरोक्षितं दिशारूपेण्हं विशाखग्ने गणते मानीशाङ्खं वैपासातु विजासस्तवानः विश्वेभिर्यद्भावनः शुक्रदेवेस्तन्नो रासु समहो भूरिमन्मा तदग्ने काव्यात्मन्मानीषा सुदुःखा चाद्यन्ते राध्यानि त्वदे द्रवीणं वीरपेशा इत्याधियेदाशुषेमर्त्याय तद्वाजीवाजं भरो विहायाभिष्टिकृज्जायते सत्यशुष्मः त्वद्रयिर्देवजोतो मयो भुस्त्वदाशर्जो ज्वाङ्गग्नेर्वा त्वामग्ने प्रथमं देवयन्तो देवं मर्तामृतमन्द्रजिह्वं द्वेषोयितमाविवा सन्धिधेभिर्दमोनुसङ्ग्रहपातिममूरम् आरे अस्मदमातिमारे अम्ह आरे विश्वां धर्मतीयन्निपासि दोषाशिवसाहसस्वनोऽग्नेयं देवाशिषशासे स्वस्ति यस्त्वामग्न इनधाते यतस्वक्तिस्त्रेऽह्नङ्गणवस्सस्मिन्नहन् ससज्जुम्नेरभ्यस्तु प्रसक्षत्तवक्रत्वा जातवेदश्चिकित्वान् इद्मयस्ते जभरच्छश्रमानो महोग्नेनीकमासा पर्यन्न स ईधानः प्रसीदोषामुषा सन्तस्मिन् रयिंसा पुष्यन् रयिंसा च देघ्नन्नमित्रान् अग्निरीशे बृहतः क्षत्रियस्याग्निर्वाजस्य परमस्य राजः दधातिरत्नं विधते विष्ठोव्यान् शङ्मर्त्याय स्वधावान् यच्चिद्धिते पुरुषत्राय विष्ठाचित्तिभिश्च क्रमाकच्चिदागाः
गृधीष्वा अस्मांगति तेरणा गान्येनां शिष्यथो विश्वाग्ने महश्चिदग्नेनासो अभिका ऊर्वा देवानां मुदमर्त्यानां माते सखाय सुतमिद्रीषां येच्छा तोकायतनाय ईशयोः यथा हत्यद्वासवो गौर्यञ्चित्पदिशितां चता जत्राः एवोश्वास्मन्मुञ्चदाव्यं प्रतार्यज्ञे वृतननायुः प्रत्यग्ने ऋषसामग्रामख्यद्विभातीनां सुमनारत्नधेयम् यातमश्विना सुकृतो दुरोणमुत्सौर्यो ज्योतिषा देवयेति ऊर्ध्वं भानुं साविता देवो अश्रे द्रप्सन्दविद्भद्गविषोणसत्त्वाः अनुव्रतं वरुणो यन्ति मित्रो यत्सौर्यं दिव्या रोहयन्ति यं सेमकृन्नन्तमासे उभृचेद्ध्रुवक्षे मानावश्यं तोर्थं तं सौर्यं हरितः सप्तयह्वे स्पृशं विश्वस्य जगातो वहन्ति वहिष्ठेभिर्वैरहन्यासितन्तोमव्ययन्नसीतिं देववस्मा दविद्मतो रश्मये सूर्यस्य चर्मेवावाधस्तमोऽप्स्वान्तः अनायतो निबद्धः कथायन्यङ्गुत्तानो वा पद्यतेन कया याति स्वधया कोदादर्श दिवस्कम्भस्सम्रतः पातिनाकं प्रत्यग्निर्षसो जातवेदाख्यद्देवो रोचामानामहोभे आनासुत्योर्गाजारथे नेमे यज्ञमुपानो यातमच्छा ऊर्ध्वं भानुं साविता देवो श्रेज्योतिर्विश्वस्मै भुवनाय कन्वन् आप्राद्या वा पृथिवी अन्तरिक्षं सौर्योर्षभिश्चैकीतानः आवहं कर्णैर्ज्योतिषागान् मे चित्रार्षभिश्चैकीतानः प्रबोधयन्ति सुविताय देव्यूषा ईयते सुजारथेन आवां वहिष्ठा हेते वाहन्तरथाश्वासौषिसोऽविष्टो मे वां मधुपेयाय सोमास्मिन् यज्ञे वृषणामादयेथाम् अनायतो निबद्धः कथायन्यङ्गुत्तानो वा पद्यतेन कया याति स्वधया कोदादर्श दिवस्कम्भसम्रतः पातिनाकम् अग्निर्होतानोध्वरे वाजी सन्परीनीयते देवो देवेषु यज्ञियाः परित्रविष्टिध्वरेयात् यज्ञरथीव आदेवेषु प्रयो दधात् परिवाजापतिः कविरग्निर्हव्यान्यक्रमेत् दधद्रत्नानि दशशे अयै सृञ्जाये पुरोदयैव वातेषां विद्यते निमोङ्गामितदम्भानः अस्याघा वीर ईवातोऽग्निरीषितमर्त्याः दिग्मजम्भस्यमेलुषाः तमर्वं तन्नसा नसिमारुषन्न दिवशुषं मर्मज्यन्ते दिवे दिवे बोधत्यन्माहरिभ्यां कुमारस्साः देव्यः अच्छानो उत उदारम् उतत्यायाजिता हरे कुमारात्साः देव्यात् प्रियाता सद्यादाधे येषवां देवाविष्णा कुमारं साः देव्यं दीर्घायोरस्तु सोमाखा यैवं देवाविष्णा कुमारं साः दैवं देवाविष्णा कुमारं साः देव्यं दीर्घायुषङ्गुणोतन असत्यो यात् मघवाङ्ग्रजीशीद्रवं तस्य हराज उपानः तस्माइदन्धः सुषमा सुदक्षामिहाभिः पित्तङ्कारते गणानः अवस्य शूराध्वानो नाम तेऽस्मिन्नो दिशमाने मन्दध्यैः शंसात्युक्थमुशनेव वेधाश्चेकदुषय सूर्याय मन्मा कवर्णनिन्यं विदथा निसा धन्वशायत्सेकं पिपानो अर्चात् दिव इत्थाजे जनत्सप्तकारुणह्ना चिच्चक्रुर्वैना गणन्ताः स्वा अर्यद्वेदि सुदुषी कमर्कैर्महिज्योतिरुचर्यद्धवस्तोः अन्धातमां सुदुधीता विचक्षेणभ्यश्चकारणतामो अभिष्टौ ववक्ष इन्दोऽमृतमजीष्युभ्यापप्रोरोदासी महित्वा अतश्चिदस्य महिमा विरेच्यभियो विश्वभुवाना बभूव विश्वान् शक्रो नर्यान् विद्वान् अपूरीरे च सखेभिर्निकामैः अस्मान् चिद्यभिर्वचोभिर्वजङ्गो मन्तं शिशव्यूरोः अपोवृत्रं वव्रिवां सम्पराहन् प्रावत्ते वज्रं पृथिवीश्चेताः प्रारणां सुसमुद्र्यान्नेनोःपतिर्भवन् च वाचा चोरधिष्णो अपोयदद्रिं पुरोहतदर्दाराविर्भवत् सर्वा पूर्व्यं ते स नो नेता वाजमादर्श भूरिङ्गोत्तरार्जुन्नङ्गीरोभिर्गणानः अच्छा कविन्द्रो मनोगा अभिष्टौ स्वरशातामघवन्नाधामानम् ऊतिभिस्तमेशिनो द्युम्नहोतो निवाया वानब्रह्मादस्योरर्थ आदस्सुघ्नामनासायाह्यस्तम्भूत्ते कुत्ससखे निकामः स्वेयो नो निशाततं सरोपाविवाञ्चकेत्सदृशति धनारे यासिकुत्सेन सरथामवस्य स्तोदो वाजसहर्योरीशानः रज्रावाचन्नगध्येयोषन् कविरेदहन् पारयाय भूषात् कुत्साय शुष्मामशन्यभरेः प्रभित्वेन हुयावं सहस्रा सद्योदस्रं प्रमृन कुत्सेन प्रसोरश्चक्रं रहतादिभीके तं विप्रमृगायं शोषवां सामृजिष्वाने वैदथिनायारन्धीः पञ्चाशत् कृष्णानि वापस्सहस्रात् कन्नपुरोजरिमा विदर्दः सूरा उपाके तन्वा अन्दधानो वियत्ते चेत्यमृतस्य वर्पाः मृगोणहस्तीते विषेमुषाणः सिंहो न भीमा आयुधानि बिभ्रात
इन्द्रं कामां सोऽयं तोऽग्मन् स्वरमेळ्हेन सवाने चकानाः शवस्य वश्यशमानासा उक्थेरो कोणरन्वा सुदृशीव पुष्टिः तमिद्व इन्द्रं सहवं हुवे मेस्ता चकार नर्या पुरोनि यो मावाते दरित्रे गध्यं जन्मोक्षो वाजम्भरात् स्परहराधाः तेग्मायदं तरशनिःपतात् कस्मिंचिच्छूरं हुके जनानां घोरायदरसंरतिर्भवात् धस्मानस्तन्वो बोधिगोपाः भुवो विदा वामदेव सिद्धीनां भुवः सखा वृको वाजा सातो तामनुप्रमाति माजा गन्मोर्षंसो चरित्रे विश्वधस्याः एभिर्भिरेन्दत्वायुभिष्टामगहद्भिर्मघवन् विश्वा आजौ द्यावोणुद्युम्नेर्भिसन्तो अर्यः क्षपो मादेयं शरदश्च पूर्वीः ये वेदिन्द्राय वृषभाय विष्णे ब्रह्मा कर्मभृगावो नरथं नो चिद्यथा न सख्या व्योषदशन्न उग्रो विताता नोपाः नूष्टुत इन्दनोग्रो नानैशं दरित्रेण द्यो ओ न पीपेः अकारित्य हरिवोर्ब्रह्मण्यं ध्यास्यामर्थ्यस्य दासाः त्वं महाङ्गन्दतुभ्यं हक्षानुक्षत्रं मह्मनामन्यतद्योः त्वं वृत्रं शवासा जघन्वान् सिन्धुं गृहीणा जग्रसानान् तवद्विशोचने मण्डे च तद्योरे तद्भूमिर्भ्यसा स्वस्याम्न्योः ऋघायन्ता शुभ्वा पर्वता सार्दन्धन्मान् चरें तापाः भ्यनद्गिरिं शवासा वज्रांष्टन्ना विष्कण्वानस्साः सानमोजासा बुधेद्वृत्तं वज्रेण मन्दसानस्सरन्ना भोजवासा हतवृष्णीः स्वीरस्ते च नितामन्यतद्योरिन्दस्कर्त वज्रांष्टन्ना विष्कण्वानस्साः सान ओजासा ओजाः भिनद्गिरिं शवासा वज्रांष्टन्ना विष्कण्वानस्साः सान ओजाः भिनद्गिरिं शवासा वज्रांष्टन्ना विष्कण्वानस्साः सान ओजाः वधेद्वृत्रं वज्रेण मन्दसानस्सरन्ना भोजवासा हतवृष्णीः स्वीरस्ते जनितामन्यतद्योरिन्दस्कर्ता सुमस्तमोऽभूत् य ईन्दजानस्वर्यं स्वज्रमणापच्युतं सदा सोनभूमा य एकैत्यावयाति प्रभो महाराजा कृष्टीनां पुरोहूत इन्द्राः सत्यमेन मनु विश्वे मदन्ति रातिं देवस्य गणतो मघोनाः सत्रा सोमा भवन्नस्य विश्वे सत्रामदा स्वभ्रातो मदिष्ठाः सत्रा भावो वसोपदर्वसो नाम दत्रे विश्वाधिथा इन्दकृष्टिः त्वमधः प्रथमं जायामानो मे विश्वाधिथा इन्दकृष्टिः त्वं प्रति प्रवता आशयान् महिं वज्रेण विरीना पर्वन् अक्षोदेच्छवा साक्षामा बुद्धं वार्णवातस्तवीषीभिरिन्द्राः दुलान्योढ्नादुषमान् ओजो वाभिनत्कुभः पर्वतानाम् अभिप्रदर्जनाय यो न गर्भं रथाय प्रयाय साकमद्रायः अतर्पयो विसता उब्ज ओर्में त्वं मृताङ्गारिणां सिन्धो न त्वं महीममणिं विश्वधेनां दुर्वि सत्रा सोमा भवन्नस्य विश्वे सत्रामदा स्वभ्रातो मदिष्ठाः सत्रा भावो वसोपदर्वसो नाम दत्रे विश्वाधिथा इन्दकृष्टिः त्वमधः प्रथमं जायामानो मे विश्वाधिथा इन्दकृष्टिः त्वं प्रति प्रवता आश्रयान् महिं वज्रेण मघवन् विवृष्टः सत्राः नन्दाधुरे शिन्तुं रमीन्द्रं महामापारं वृषभं सुवज्रं हन्तायो वृत्तं सनीतोतवा दन्दाता मघानि मघवा सुराधाः अयं वृतश्चाते ते समीचीर्य आदिशो मघवा शन्वेकाः अयं वाजं भरतीयं सनोत्यस्य प्रियः सखे स्याम अयं शृण्व्याधुजेन्नुतघ्नन्नयमुत प्रकरणते युधागाः यदा सत्यङ्ग्रोणते मन्यमिन्द्रो विश्वं दृढं भाजते जातस्मात् समिन्द्रो गाजयत् संहिरण्यासमश्व्यामघवायोः पूर्वेः येभिर्नृभिर्नृतामो अस्य शाकैरायो विभक्ता संभरश्चवस्वाः कियत् स्विदिन्दोऽध्येति मातुह्येत् पितुर्जानितिर्यो जजाना जो अस्य शुष्वं हुकैर्यर्तिवातो न ज्योतिस्तनेद्भिरभ्रैः क्षियन्तं तमक्षीयन्तं कुणोति यर्तिरेणुं मघवा समोहं विभञ्जनुरशनीमाञ्जुवद्योऋतुस्तोतारं मघवावसोदात् अयं चक्रमेशसूर्यस्नेताशं रेरमत्ससमानम् आकृष्णेन्दुरानोजे घर्तित्वजो बुद्ध्यारजासोऽस्योनो अशिक्नाय जामानो न होता कव्यन्तेन्द्रं सख्याय विप्राश्वायन्तो वृषाणं वातियन्तः सनीयन्तो जनितामक्षीतो धिमाच्यावयामोवतेन कोशं त्रातानो बोधितदृशानापिराभिख्यातामरुडिता सौम्यानां सखा पिता पितृतामः पितॄणां गर्ते लोकमुषते वा योधाः सखीयतामाविता बोधिसखा गणानिं दस्तुवते वयोधाः वयं ख्याते चक्रमासवाधा अभिषमेभिर्महयन्तेन्द्र स्त इन्द्रो मघवायद्धा वृत्रा भोरेण्यको प्रतिनिहन्ति अस्य प्रियो जारिताय स शर्मन्नकिर्देवा वारें तेन मत्ताः एवानिन्द्रो मघवा विरप्शीकरत् सत्याचर्षिणे धृता नर्वा त्वं राजा वनुषां धेखस्मे धिषवो माहिने यज्जारित्रे नूष्टुत इन्दनुग्रो नानैशं धरित्रे नद्यो
नपीपेः अकारिते हरिवोर्ब्रह्मणव्यं ध्यास्यां रथ्यस्य दासाः अजं पन्थानो वित्थः पुराणो यतो देवा उदजायन्ते विश्वे अतश्चिदाजानश्रेष्ठप्रबुद्धो मातरा ममुया पत्तावेकः नाहमतो निराया दुर्गहेतत्तीरश्चदा पार्श्वान्निर्गमानि बहूनि मे कृता कृत्वानि युध्ययित्वेन संत्वेन पृच्छै परायतीं मातरमन्वाजष्टननुगान्यनुगामानि तुष्टुर्गृहापि वत्सोममिन्द्रश्चदधन्यं संवोस्तस्य किं सरधक्नवद्यं सहस्रं मासो जभारा शरदष्टपूर्वेः न हीन्वस्य प्रतिमा नमस्यन्तर्जाते शूतये जनित्वा अवद्यमेव मन्यामाना गुहा करीन्द्रं माता वीर्येणान्निरुष्टम् अथोदस्तात् स्वयमत्कं वसानारोदस्यपनाज्जायमानः एतार्षन्त्यललाभवन्तेरृतावरेरवसङ्क्रोशामानाः एता विपरच्छगमिदम्भानन्ति कमापोद्रिं परिधिं रोचन्ति किमुष्वदस्मै निविदो फलन्तेन्द्रस्यावद्यं देधिशं तापाः ममेतान् पुत्रो माहता वधेना वृत्रन्ता घन्वाङ्गाश्रितद्विसिन्धोन् मम चनत्वा युवतिः परास मम चनत्वा कुशवा जगारा मम चिदा पशिषा वेवं मृड्युर्मम चिदिन्दः सह सोदा तिष्ठद मम चनते मघवन्व्यं सोनविद्वाङ्गपहनो जघाना अधानिविद्ध उत्तारो बभूवाञ्छिरो दाशस्य सम्पीनग्वधेन गृष्टिस्सा सोऽस्तवीरन्थ वागामाना धृश्यं वृषभन्तं रमीन्द्रम् अरेळं वत्सञ्चरथाय माता स्वयं गातुं तन्वा इच्छमानम् उत माता माहिषमन्वावेन दमीत्वा जहति पुत्रदेवाः अथा ब्रवीद्वक्त्रमिन्द्रो निःशंसके विष्णो वितरं विक्रामस्व कस्ते मातरं विधवामचक्रच्छयं कस्त्वामाजिघां सच्चरं दं कस्ते देवोऽधिमारडेकासेद्यत् प्राक्षीणाः पितरं परिगृह्य अपत्याशुना आम्दानि पेचेन देवेषु विद्यामर्डितारम् अपश्यञ्जाया ममाहीयमानाधामे श्येनो मध्वाजा भारा एवात्वामिन्दवजिन्नत्र हरिः ओम्।